सर्वाणि रूपाणि विचित्य धीरो नामानि कृत्वा अधिवदनु यदास्ते नर्यप्रजां मे गोपाय अमृतत्वाय जीवसे जातां जनिष्यमाणां च अमृते सत्ये प्रतिष्ठिताम् अधर्वपितुं मे गोपाय रसमन्नमिहायुषे अदब्धायोषीतनो अविशनः पितुं कृणो मंगलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मंगलम्। सहित श्री सत्यनारायण स्वामिने महानीराजनं दर्शयामि आचमनीयं समर्पयामि नमस्करोमि। लक्ष्मीरमण गोविंद। ओम धाता तत्सर्वं व्याप्य नारायणस्थितः तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रदेकाशको हृदयं चाप्यतामुखम् अधो निश्चावितस्यान्तेनाभ्यामुपनितिष्ठति मालाकुलं भाति विश्वस्यागतनं महतो सन्ततगुं शिलाभिस्तुलम्भत्याघोषसन्निभं तस्यान्तशरगो सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोग्रभुग्विभजन् तिष्ठन्नाहारमधरः कविः गोर्थमधश्याये रश्मयस्तस्य सन्तता तापगसिस्कन्धमध्यस्तात् विद्युल्लेखे बभास्वरा नीवारशोकवर्तन्वी पीताभास्वत्यनूपमा शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्म स शिवः सहरिश्चेन्द्रः सोऽक्षरः परमस्वराट् पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपतायतनं वेद आयतनवान् भवति आपो वा मुष्यतपतायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति चन्द्रमसा आयतपो वै चन्द्रमसा आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति तद्विष्णोर्बलबाहुः आदीप्तिः किं परायणम् एको यद्धारगद्देवः
तेजसे रोदसी उभे वाताद्विष्णोर्बलबाहुः अक्षरादीप्तिरुच्यते प्रपदाद्धारगत्यवः विष्णोरेकमुत्तमम् आदनुष्व प्रदनुष्व धमाधमसन्धवा आदित्ये चन्द्रवर्णना प्रमादेहि यः पुमानो इतः सिक्तगो सूर्यगतम् चन्द्रमसेरसङ्गृधे आराधन्यनयाग्रेऽग्निम् य एको रुद्र उच्यते पुरुषस्य विद्महात्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णगणाय धीमहि तन्नः षण्मुखः प्रचोदयात् वेदात्मनाय विद्महे वक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्गुष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गः प्रचोदयात् परमादेवी शतमूलः शताङ्कुरा सर्वगो हरतु मे पापन्दोर्वादस्वप्ननाशने काण्डात् प्ररोहन्ते परुषः परे देवानो दूर्वे प्रतनु सहस्रेण शतेन च शतेन प्रधनोषु सहस्रेण विरोहसि यास्ते देवीष्टके विधेम हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे जातवेदसे सुनवामसोमराति यतो निदहाति वेदः सनपरशतत दुर्गाणि विश्वानावे वसन्तन्दरिदात्यग्निः तामग्निवर्णां तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टा दुर्गान् देवी गोचरणमहं प्रपद्ये सुतरसतरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा तोश्च पृथ्वी बहुलान उर्वे भवातो गायतनयाय शय्यो श्वानिनो दुर्गः जातवेदः सिन्धुं न नावादुरितादिपर्षि अग्ने अत्रिमन्मनसा गृह्णानोऽस्माकं बोध्यविदातनूना कृतनाजितगो सहमानमग्रमग्निगो हवेम परमात्सधस्थात् परशदति दुर्गाणि विश्वाक्षामद्देव अधिदुरिदात्यग्निः रत्नोषिकमेड्यो अध्वरेषु सनात्सः दानव्यश्च सत्सि काञ्चाग्ने तनवं विप्रगत्पात्मभ्यञ्जसौ भगमागजस्वा गोभिर्जुष्टमयजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवे लोक इह महदगन्ता कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयातु सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवत्पमाण भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनाय नमः घोरेभ्यो च घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो
रुद्र प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्मः समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु देवाय वै श्रवणाय महाराजाय नमः ॐ तत्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः चरति भूतेषु गुहायां विश्वमूर्तिषु यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वगो रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः पापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरो ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर् ब्रह्म शिवो मे अस्तु सदा शिवो लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी भूतसमस्तदेव वनिताल्लोकैकदीपाङ्कुरा श्रीमन्मन्दगडाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा त्रैलोक्यकुटुम्बिनीं सरसितां वन्दे मुकुन्दप्रिया लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशोपाशमभीतिमुद्रां करेर्वहन्तीं कमलासनस्थां बालार्धकोटिप्रतिभान्द्रनेत्रां भजेऽहं मां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयातु यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिनीलस्य परः स महेश्वरः श्री सांगसपरिवार श्रीरमासहित वीरवेङ्कट सत्यनारायण स्वामिने नमः तव पादारविन्दयोः अनेक वेदोक्त दिव्य सुवर्ण मन्त्रपुष्पाञ्जलिं समर्पयामि यजमानस्य गोत्रोद्भवस्य शाण्डिल्यस्य गोत्रोद्भवस्य भानुप्रसादनामधेयस्य धर्मपत्नी समेतस्य शाण्डिल्यनामधेयस्य धर्मपत्नी समेतस्य यजमानस्य कौटिल्यनामधेयस्य धर्मपत्नी समेतस्य सह कुटुम्बानां सर्वेषां यजमानानां क्षेमस्थैर्यधैर्यवीर्यविजयाभय आयुः आरोग्य ऐश्वर्याभिवृद्धिरस्य यजमानस्य चिन्तितमनोरथसिद्धिरस्तु मनःसङ्कल्पसिद्धिरस्तु यजमानस्य जन्मलग्नवशात् जन्मनक्षत्रवशात् जन्मराशिवशात् गोचारवशात् ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त आनुकूल्यताफलसिद्धिरस्तु सकलगण्डदोषनिवारणाफलसिद्धिरस्तु आवयोः सकलसन्मङ्गलावाप्तिरस्तु यजमानस्य अधिदेवता सहित आदित्यादि नवग्रह देवता विशेषेण रमासहित श्री सत्यनारायण स्वामी देवता परिपूर्ण अनुग्रह प्रसाद फलसिद्धिरस्तु అలా కొంచెం తులసి వేసేయండి అలా పేటల వెనకాతలకు వచ్చి ప్రదక్షిణ చేసుకోండి వేసేయండి అలా వెనకాతల పేటల వెనకాతలు ప్రదక్షిణ చేసుకోండి ఓం యాని కాని జన్మాంత కృతాని దాన ప్రణస్య ప్రదక్షిణపదే బాబోహం బాపకర్మాహం బాపాత్మా బాపసంభవాయ మామవ్యాదేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి తమేవ శరణం మమ తస్మాత్కారుణ్యభావేన రక్ష రక్ష రమాపదే రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః ఆత్మ ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి ఉరసా శరసా దృష్ట్యా మనసా వచసా తథా అభ్యాంగరాభ్యాంగరణాభ్యాం ప్రణామోష్టాంగముచ్యతే సాష్టాంగ నమస్కారాన్ సమర్పయామి ఇలాగ కొంచెం తూర్పుగా కూర్చుంటే మాకు ఇలా కూర్చుంది మొత్తం ఉపచారాలు చేసేస్తాం అంటే ఆశీర్వచనం చేస్తాం తర్వాత చేస్తాం వాగీశం వరదాయకం సగుణంచ గుణాతీతం గోవిందం గరుడధ్వజం జనార్దనం జనానందం జానకి వల్లభం హరిం ప్రణమామి సదా భక్త్యా నారాయణం అజంపరం దుర్గమే విషమే ఘోరే శత్రువుణ పరిపీడితే
విస్తారయతు సర్వేషు తదానిష్ట భయేషు చ నామాని ఏతాని సంకీర్త్య ఫలం ఈప్సితం ఆప్నుయాత్ సత్యనారాయణం దేవం వందేహం కామదం ప్రభుం లీలయా వితతం విశ్వం ఏన తస్మై నమో నమః. రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. అనేక ప్రార్థన నమస్కారాన్ని సమర్పయామి. అలా ఫలం పట్టుకొని నమస్కారం చేసుకుని చెప్పండి. ఇదం ఫలం మయా దేవ స్థాపితం పురతః తవ తేన మే సఫల అవాప్తి భవే జన్మని జన్మని. అలా నమస్కారం చేసుకొని మీకు మనసులో ఎటువంటి కోరిక ఉందో తలచి ఆ స్వామికి నమస్కారం చేసుకొని ఆ ఫలాన్ని అలాగా స్వామివారి యొక్క పాదుకల దగ్గర ఉంచండి. రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. ఫలం సమర్పయామి. అక్షతలు చేత చెప్పండి. మంత్రహీనం క్రియాహీనం భక్తిహీనం జనార్దన యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తుతే అనయా ధ్యాన ఆవాహనాది పూజయా భగవాన్ సర్వాత్మక మండపస్థిత ఆవాహిత సర్వదేవత రమాసహిత శ్రీ సత్యనారాయణ స్వామినః సుప్రీతః సుప్రసన్నః వరదో భవతు. ఆయన చేతులు అక్షతలు వేసేయండి అమ్మా. అక్షతలు నీళ్ళు ఇలా మీరు దాంట్లో విడిచిపెట్టేసి అగోని పాత్ర అక్షతలు నీళ్ళు అలా విడిచిపెట్టి యజమానస్య మనశ్శంకల్ప సిద్ధిరస్తు. రమాసహిత శ్రీ సత్యనారాయణ స్వామి దేవత పరిపూర్ణ అనుగ్రహ ప్రసాద సిద్ధిరస్తు. అలా కుంకుమ ఉంది కదా, కుంకుమ నలుగురు కూడా కుంకుమ పూజ చేసిన కుంకుమ తీసుకొని నలుగురు కూడా నుదుట ధరించండి. సహస్రపరమాదేవి శతమూల శతాంకురాం సర్వగుం హనతు మే పాపం దూర్వా దుష్స్వప్ననాశిని. తీసుకోండి. నమో బ్రహ్మణే నమో స్వగ్నయే నమః పృథివ్యై నమః ఓషాధేభ్యః నమో వాజే నమో వాజస్పదాయ నమో విష్ణవే మహతే కరోమి. ఓం శాంతి శాంతి శాంతి. ఉద్యన్మిత్రాయ వరుణాయ సత్యం భగందే వత్రాదిదేశ్యామతవ ప్రియా హరయమన్ గృణంతాః ఉత్సూర్యో బృహదచ్చేం శిశ్రేత్పురవిశ్వాదనే మమానుషాణాం సమాదివాదాదృశే రోజామానః కృత్వా కృతः సుక్రోధः కర్తృభిర్భూత్ ససోయం మే అగ్నయే వినస్సహస్రం శురతో వృదావానో వరుణో మిత్రో అగ్నిః యచ్చందు చంద్రా ఓపమన్నో కమానః కామం భూపనందస్తవానాః ఉద్వేత ప్రథవీతాజనానాం మహాన్ కేతుర్నమః సూర్యస్య సమానం చక్రం పర్యావివ ఏష మే దేవస్య విదాతచ్ఛందయస్య మానన్న బ్రాహ్మణాదిధామ దివో రుక్మా రజక్షా ఉదేన దూరే అక్షరస్తనిర్భ్రాజమానః నూనంజనా సూర్యేణ ప్రసూతాయనర్థాని గణమనమాసి చక్రమృతా గాతమస్మేష్యేనో నదీయన్నన్వే పాఠా దేవా అవజా సప్తధామాభిః
इदं विष्णुर्विचक्रमे त्रेधा निदादे पदम् समूढमस्य मां सुरे सविता पश्चादात् सविता पुरस्तात् सवितोत्तरात् सविता धरात् सविता नः सुवनु सर्वदा सवितानो राधतान् दीर्घमायुः स्वस्ति दक्षिणद्वारे यजुर्वेदप्रिये यजुर्वेदसेवामवधार्य प्रथमतः शुक्लयजुर्वेदकाण्वशाखमवधार्य ॐ श्रीगुरुभ्यो नमः हरिः ॐ अपोऽत् आपः परिवाहिनी स्थराष्टदा राष्ट्रं मे देहि स्वाहा आपः परिवाहिनी स्थराष्टदा राष्ट्रममुष्मै देहि अपाङ्गर्भोऽसिराष्टदा राष्ट्रं मे देहि स्वाहा अपाङ्गर्भोऽसिराष्टदा राष्ट्रममुष्मै देहि अपाम्बदीरसिराष्टदा राष्ट्रं मे देहि स्वाहा अपाम्बदीरसिराष्टदा राष्ट्रममुष्मै देहि सूर्यावर्चसस्थराष्टदा राष्ट्रं मे दत्त स्वाहा सूर्यावर्चसस्थराष्टदा राष्ट्रममुष्मै दत्ता सूर्यत्वजस्थराष्टदा राष्ट्रं मे दत्त स्वाहा सूर्यत्वजस्थराष्टदा राष्ट्रममुष्मै दत्ता व्रजक्षितस्थराष्टदा राष्ट्रं मे दत्त स्वाहा व्रजक्षितस्थराष्टदा राष्ट्रं मे दत्ता भाषास्थराष्टदा राष्ट्रं मे दत्त स्वाहा भाषास्थराष्टदा राष्ट्रममुष्मै दत्ता मान्दास्थराष्टदा राष्ट्रं मे दत्त स्वाहा मान्दास्थराष्टदा राष्ट्रममुष्मै दत्ता शक्वारीस्थराष्टदा राष्ट्रं मे दत्त स्वाहा शक्वारीस्थराष्टदा राष्ट्रममुष्मै दत्ता जनभृतस्थराष्टदा राष्ट्रं मे दत्त स्वाहा जनभृतस्थराष्टदा राष्ट्रममुष्मै दत्ता विश्वभृतस्थराष्टदा राष्ट्रं मे दत्त स्वाहा विश्वभृतस्थराष्टदा राष्ट्रममुष्मै दत्ता आपस्वाराढ्यस्थराष्टदा राष्ट्रममुष्मै दत्ता हिरण्मयेन पात्रेण सत्यस्यापेदं मुखम् तत्त्वं बोधन्नपावृण सत्यधर्माय तृष्णये पोषन्ने गरुहेयमधूर्यप्राजापत्यव्यो रश्मीन्थमोहतेजो यत्ते रूपं कल्याणदमं दत्ते वसो पुरुषसोऽहमस्मि वायुरनीलममृतमथेदं भस्मान्तभ्यो शरीरम् ॐ कृतो स्मरा कृतज्ञस्मार कृतो स्मरा कृतज्ञस्मारा अग्नेन यासुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् क्षयोऽध्यस्मज्जोरानमेनो भूयिष्ठान्तेन मारुक्तिं विधेम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 ॐ अधे आयङ्गो वृषणेर्ग्रामे दासादन्मातारं पुरा पेतारं च परायन् स्वाहा अन्तश्चारातिरोचानास परानादापानाति भगियन्माहेखो देवं मा त्रिघो शब्दामभ्येराजाते वाक्पातङ्गायादेयाते प्रातिवस्तो राहतियो वे अग्निर्ज्योतिर्ज्योतिरग्नेः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा स्वस्ति
पश्चिमद्वारे सुभागाराय समिषामधेम नमो मह्यं न उत चक्षुषे ते मरुतां वेदस्तदहं गृह्णामि हनुमन्नस्व सुयता यदामदुष्टं देवानामिदमस्तु हव्यं देवानामेष उपनाः आसीदपाङ्गर्भ ओषधे संयुक्तः सोमस्कत्रप्समवर्णीतपूषा प्रहन्नत्रभवत्तदेशां पितावत्सानां पतिरग्नियानामथो पितामहयूष आम्यक्षामस्तु घृतमस्करेतः मरुतराज्ञा यत्वा गोहवन्तमरुतस्वर्गाः वर्ष्मन् क्षत्रस्कककुभिशिश्रयाणस्ततो न उग्रो विभजा वसूनि व्युर्धेन वा एष पशुना यजते यस्येतानि न क्रियन्त एष हत्वे समृद्धेन यजते यस्येतानि क्रियन्ते ॐ भर्ता संह्रियमानो बिभर्ति एको देवो बहुना निविष्टः यदा भारं तन्द्रयते स भर्तुम् निधाय भारं पुनरस्तमेति तमेव मृत्युममृतं तमाहुः तं भर्तारं तमगोप्तारमाहुः स भृतो भ्रियमानो बिभर्ति य एनं वेद सत्येन भर्तुं सत्यो जातमुत दहात्येषः उतो ददरन्तन्न दहाग्रेगम् उतो बहूनेकमहर्जहार अतन्द्रो देवः सदमेव प्रार्थः यस्तद्वेदयत बभूव सन्धान्तयागो सन्दधे ब्रह्मणेशः रमते तस्मिन्नुदजीर्णे शयाने नैनं दहात्यः सुपूर्व्येषु त्वामापो अनुसर्वाश्चरन्ति दानतीः वत्सं वयसा पुनानाः त्वमग्निगो हव्यवाहगो समंसे त्वं भर्ता मातरिष्वा प्रदानां त्वं यज्ञस्त्वमुपेवासि सोमः तव देवाः वमायन्ति सर्वे त्वमेकोऽसि बहूननुप्रविष्टः नमस्ते अस्तु सोमो मेधि नमो वामस्य शृणुतगोहवं मे त्वजापानावधिरगो सञ्चरन्तौ स्वयामिवां ब्रह्मणा दूर्तमेतम् योमान्वेष्टितं जहितं युवाना प्राणापानौ संविधानौ दहितम् अमुष्यानुसामासङ्गसाधां तं मे देवा ब्रह्मणा संविधानौ वधाय दत्तन्तमः गोहनामि असज्जजान सदा बभूव यञ्जजानसो गोपो अस्य यदा भारं तन्द्रयते स भर्तुं परस्य भारं पुनरस्तमेति तद्वै त्वं प्राणो अभवः महान् भोगः प्रजापतेः हृदः करिष्यमाणः यद्देवान् प्राणयो न वा स्वस्ति पश्चिमद्वारे सामवेदप्रिये सामवेदसेवामवधार्य अग्नायाहिवीतये गृणानो हव्यदातये निहोता सत्स्यपरेशि तत्सामगायन्नास्ते श्लोककृत अहमस्मि प्रथमदास्य पूर्वं देवेभ्यो अमृतस्य भाग्यो माददाति स इदेवमा विश्वं भुवनमभ्यभवां वर्णज्योतिः उत्तरद्वारे अथर्ववेदप्रिये अथर्ववेदसेवामवधार्य ॐ जरायुधः प्राथम उश्रयो वृषावादभ्रजास्तनयन्नेति पृष्ट्या स नो मृडाति तन्वा रुजुगोरुजन्य एकमोजस्त्रे धावे चक्रमे तमे मृडता देवाना अधिदेवा उदिते
दीर्घायुत्वाय बृहतेरनाय ऋष्यन्तो दक्षामानाः सदैव मनिं विष्कन्दधूषानञ्जङ्गिडम्बे भ्रमो वयं जिङ्गिडो जम्भाद्विषराद्विष्कन्धादभिषोजानात् मनिः सहस्रावीर्यः परेणः पादो विश्वदाः अयं विष्कन्धं सहतेयं बाधते अत्रिणाः अयन्नो विश्वभेषजो जङ्गिडः पात्वं हासः देवैर्दत्तेन मनिना जङ्गिडेन मयो भुवा विष्कन्धं सर्वारक्षां सिप्यायामे सामहे स नश्चामा जङ्गिडश्च विष्कन्धादभिरक्षताम् अरण्यादन्याभ्रोतः कृष्या अन्योरसेभ्यः कृत्या दोषेरयं मनिरथो अराति दोषेः अथो सहस्वाञ्जङ्गिडः प्रणायों शिदारिषतो स्वस्ति सर्वद्वारे उपनिषत्सेवामवधारय वेदमनोच्याचार्योन् देवादिनमनुशास्ति सत्यं वद धर्मं चरा स्वाध्यायान् मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तं मा व्यवच्छेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं भूत्केन प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्केन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव अन्यनवद्यानि कर्माणि तानि सेवितव्यानि इतराणि यान्यस्माकगो सुचरितानि यानि त्वया भास्यानि नो इतराणि एतास्मच्छ्रेयागुंसो ब्राह्मणा तेषां दयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयम् ह्रिया देयं धिया देयम् संविदा देयं अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः आयुक्ताः मोक्षा धर्मकामाः स्युः ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः आयुक्ताः मोक्षा धर्मकामाः स्युः ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषदो एतदनुशासनम् एवमुपासितव्यम् एवमुचैति स्वस्ति రండి బాలప్రసాద్ గారు మీ దంపతులు కూడా కూర్చోండి ఓం యో వేదాం బ్రహ్మణో వేద అమృతేనావృతాం పురీ तस्मै ब्रह्मण ब्रह्मादाय कीर्तिं प्रदां ददुः गदेनैवैनं प्रणयति ब्राह्मणाय श्रेयोद्धरे ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिर्धरति देवतेर्वै देवतास्मा सर्वा वेदविदब्रह्ममेव तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्नः श्रीलङ्कीर्तयेते ता एव देवताः प्रीणाति पर्याप्त्यानन्दरायाय सर्वस्तोमोदिरात्रौ उत्तममहर्भवति सर्वस्याप्ये सर्वसजित्ये सर्वमेव तेनाप्नोति सर्वं जयति शतञ्चैव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुर् वर्धयेनावर्धयन् शतमेनमेव शतात्मानं भवति शतमनन्दं भवति ऐश्वर्यं भवति शतमिति शतं दीर्घमायुः अर्धाग्ने हविषोदशानो घृत प्रेयसि महिमहि प्रेयसि प्रेयसि महि विश्रुति विश्रुति महि प्रेयसि प्रेयसि महि विश्रुति महि विश्रुति विश्रुति महि महि विश्रुत्येतान्येतानि विश्रुति महि महि विश्रुत्येतानि
विश्रुत्येतान्येतानि विश्रुति विश्रुत्येतानि तेत एतानि विश्रुति विश्रुत्येतानि ते एतानि तेत एतान्येतानि ते अग्नये अग्नयेत एतान्येतानि ते अग्नये ते अग्नये अग्नये ते अग्नये नामानि नामान्यग्नये ते अग्नये नामानि अग्नये नामानि नामान्यग्नये अग्नये नामानि सुकृतको सुकृतं नामान्यग्नये नामानि सुकृतं नामानि सुकृतको सुकृतं नामानि नामानि सुकृतं मामा सुकृतं नामानि नामानि सुकृतं मा सुकृतको सुकृतं मा देवेषु देवेषु मा सुकृतको सुकृतं मा देवेषु सुकृतमिति सुकृतं मा देवेषु देवेषु मा देवेषु प्रोदात् प्रोदात् देवेषु मा देवेषु प्रोदात् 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 देवेषु देवेषु प्रोदात् ते प्रोदात् देवेषु देवेषु प्रोदात् ते प्रोदात् ते प्रोदात् प्रोदात् देवेभ्यो देवेभ्य प्रोदात् प्रोदात् देवेभ्य देवेभ्य एवैव देवेभ्य देवेभ्य एव देवेभ्य एवैव देवेभ्य देवेभ्य एवैनमेव देवेभ्यो देवेभ्य एवैनम् वेदयत्यन्मनो वेदयति वेदयत्यन्वेन मनो वेदयति वेदयत्यन्वेनौ अन्वेन वन्वन्वेनं देवा देवायेन वन्वन्वेनं देवा एनं देवा देवायेनमेनं देवा बुध्यन्ते बुध्यन्ते देवा एनमेनं देवा बुध्यन्ते देवा बुध्यन्ते बुध्यन्ते देवा देवा बुध्यन्ते बुध्यन्ते इति बुध्यन्ते श्रियमेवावरुन्धे भोवे राष्ट्रस्य शेतो वातः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति प्राग्दिग्भागे इन्द्रो देवता दक्षिणदिग्भागे यमो देवता यमप्रसादात् एचे दिग्भागे वरुणो देवता वरुणप्रसादात् उदेचे दिग्भागे कुबेरो देवता कुबेरप्रसादात् सर्वदिग्भागे ब्रह्मा देवता ब्राह्मणप्रसादात् सोमेन राज्ञा सर्वादिशो जयति य एवं वेद शतमानं भवति शताशोभनः कल्याणः श्रीर्वक्षमारोग्यमावेधाच्छोभामानं महीयते धान्यं धनं पशुं प्रपत्रलाभं शतसंवत्सरं दीर्घमायुः स्वस्ति मंत्रार्थाः सत्याः सफलाः सन्तु वेदोक्तं परिपूर्णमायुष्यमस्तु अनयोर्दम्पत्योः यावज्जीव सुदीर्घ सौभाग्य सौमाङ्गल्य सिद्धिरस्तु अनयोर्दम्पत्योः सर्वदा अन्योन्यं प्राप्तिरस्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु यजमानस्य गृहे धनकनक वस्तुवाहन विविध अष्टैश्वर्य प्राप्तिरस्तु दम्पत्योः शीघ्रमेव सुपुत्रिका सुपुत्र प्राप्तिरस्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु रमासहित वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह प्राप्तिरस्तु।
श्रीपादशरणं श्रीपादशरणं भजे श्रीपादशरणं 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 भजे श्रीपादशरणं भजे श्रीपादशरणं श्रीपादशरणं भजे कन्नेश्वराय श्रीपाद